श्रीमात्रे नमः श्रीललितास्तोत्तरा शतनामावळी ध्यानश्लोकः सिन्दूरारुणविग्रहं त्रिनयनां माणिक्यमौलिस्फुरत् तारनायकशेखरां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्तरक्तचरणां ध्यायेत्परामम्बिकाम् ॐ ऐं ह्रीं श्रीं रजताचलशृङ्गाग्रमध्यस्ताय नमो नमः ॐ ऐं ह्रीं श्रीं हिमाचलमहावंशपावनायै नमो नमः ॐ ऐं ह्रीं श्रीं शङ्करार्धाङ्गसौन्दर्यशरीराय नमो नमः ॐ ीं श्रीं लसन्मरकथतस्वच्छविग्रहाय नमो नमः ॐ ऐं ह्रीं श्रीं महतिशयसौन्दर्यलावण्यायै नमो नमः ॐ ऐं ह्रीं श्रीं शशाङ्कशेखरप्राणवल्लभायै नमो नमः ॐ ऐं ह्रीं श्रीं सदा पञ्चदशात्मैक्यस्वरूपायै नमो नमः ॐ ऐं ह्रीं श्रीं वज्रमाणिक्यकटकिरीटायै नमो नमः ॐ ऐं ह्रीं श्रीं कस्तूरितिलकोल्लासितनिटलायै नमो भस्मरेखाङ्कितलसन्मस्तकायै नमो नमः ॐ ऐं ह्रीं श्रीं विकशाम्भोरुहदळलोचनाय नमो नमः ॐ ऐं ह्रीं श्रीं शरश्चाम्पेयपुष्पाभनासिकायै नमो नमः ॐ ऐं लसत्काञ्जनताटङ्कयुगलायै नमो नमः ॐ ऐं ह्रीं श्रीं मणिधर्पणशङ्काशकपोलायै नमो नमः ॐ ऐं ह्रीं श्रीं ताम्बूलपूरितस्मेरवदनाय नमो नमः ॐ ऐं ह्रीं श्रीं बीजवदनायै नमो नमः ॐ ऐं ह्रीं श्रीं कम्बुपूगसमच्छायकन्धराय नमो नमः ॐ ऐं ह्रीं श्रीं सुहरायै नमो नमः ॐ ऐं ह्रीं श्रीं गिरीशबद्धमाङ्गल्यमङ्गलायै नमो नमः ॐ ऐं ह्रीं श्रीं पद्मपाशाङ्कुशलसत्कराब्जाय नमो नमः ॐ ऐं ह्रीं श्रीं पद्मकैरवमन्दारसुमालिन्यै नमो नमः ॐ ऐं ह्रीं श्रीं सुवर्णकुम्भयुग्माभक्सुकुशायै नमो नमः ॐ ऐं ह्रीं श्रीं रमणीयचतुर्बाहुसंयुक्तायै नमो नमः ॐ ऐं ह्रीं श्रीं कनकाङ्गदकेयूरभूषितायै नमो नमः ॐ ऐं ह्रीं श्रीं बृहत्सौवर्णसौन्दर्यवसनायै नमो नमः ॐ ऐं ह्रीं श्रीं बृहन्नितम्बविलसज्जगनाय नमो नमः ॐ ऐं ह्रीं श्रीं सौभाग्यजातशृङ्गारमध्यमायै नमो नमः ऐं ह्रीं श्रीं रञ्जितायै नमो नमः ॐ ऐं ह्रीं श्रीं पारिजातगुणाधिक्यपदाब्जाय नमो नमः ॐ ऐं ह्रीं श्रीं सुपद्मरागशङ्काशचरणायै नमो नमः ॐ ऐं ह्रीं श्रीं कामकोटिमहापद्मपीठस्थाय नमो नमः ॐ ऐं ह्रीं श्रीं श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमो नमः ॐ ऐं ह्रीं श्रीं चचामरमावाणीबीजितायै नमो नमः ॐ भक्तरक्षणदाक्षिण्यकटाक्षायै नमो नमः ॐ ऐं ह्रीं श्रीं भूतेशालिङ्गनोद्भूतपुलङ्गाख्यै नमो नमः ॐ ऐं ह्रीं श्रीं अनङ्गजनकापाङ्गवीक्षणायै नमो नमः ॐ ऐं ह्रीं श्रीं ब्रह्मोपेन्द्रशिरोरत्नरञ्जिताय नमो नमः ॐ ऐं ह्रीं श्रीं शचीमुख्यामरवधूसेवितायै नमो नमः ॐ ऐं ह्रीं श्रीं लीलाकल्पितब्रह्माण्डमण्डलायै नमो नमः ॐ ऐं ह्रीं श्रीं अमृतादिमहाशक्तिसंवृतायै नमो नमः ॐ ऐं ह्रीं श्रीं एकातपत्रसाम्राज्यदायिकायै नमो नमः ॐ ऐं ह्रीं श्रीं शनकादिसमाराध्यपादुकायै नमो नमः ॐ ऐं ह्रीं श्रीं देवर्षिभिस्तूयमानवैभवायै नमो नमः ॐ ऐं ह्रीं श्रीं कलशोद्भवदूर्वासपूजितायै नमो नमः ॐ ऐं ह्रीं श्रीं मत्थेभवक्त्रषड्वक्त्रवत्सलायै नमो नमः ह्रीं श्रीं मध्यवर्यै नमो नमः ॐ ऐं ह्रीं श्रीं सुदेहायै नमो नमः ॐ ऐं ह्रीं श्रीं शशाङ्कखण्डसंयुक्तमकुटायै नमो नमः ॐ ऐं ह्रीं श्रीं मत्तहंसवधूमन्दगमनाय नमो नमः ॐ ऐं ह्रीं श्रीं वन्दारुजनसन्दोहवन्दितायै नमो नमः ॐ ऐं ह्रीं श्रीं अन्तर्मुखजनानन्दफलदायै नमो नमः ॐ ऐं ह्रीं पतिव्रताङ्गनाभीष्टफलदायै नमो नमः ॐ ऐं ह्रीं श्रीं अव्याजकरुणापूरपूरितायै नमो नमः ॐ ऐं ह्रीं श्रीं नितान्तसच्चिदानन्दसंयुक्तायै नमो नमः ॐ ऐं ह्रीं श्रीं प्रकाशायै नमो नमः ॐ ऐं ह्रीं श्रीं रत्नचिन्तामणिगृहमध्यस्थाय नमो नमः ॐ ऐं ह्रीं श्रीं हनिवृद्धिगुणाधिक्यरहितायै नमो नमः ॐ ऐं ह्रीं श्रीं महापद्माटवीमध्यनिवासायै नमो नमः महा। ॐ ऐं ह्रीं श्रीं जाग्रत्स्वप्नसुषुप्तीनां साक्षिभूत्यै नमो नमः ॐ ऐं ह्रीं श्रीं महापापोघतापानं विनाशिन्यै नमो नमः ॐ ऐं ह्रीं श्रीं दुष्टभीतिमहाभीतिभञ्जनाय नमो नमः ॐ ऐं ह्रीं श्रीं समस्तदेवदनुजप्रेरकायै नमो नमः ॐ ऐं ह्रीं श्रीं समस्तहृदयाम्भोजनलयायै नमो नमः ॐ ऐं ह्रीं श्रीं अनाहतमहापद्ममन्दिरायै नमो नमः ॐ ऐं ह्रीं श्रीं सहस्रारसरोजातवासितायै नमो नमः ॐ ऐं ह्रीं श्रीं पुनरावृत्तिरहितपुरस्तायै नमो नमः ॐ ऐं ह्रीं श्रीं वाणी गायत्री सावित्री सन्नुतायै नमो नमः ॐ ऐं ह्रीं श्रीं रमाभूमिसुताराध्यपदाभ्यायै नमो नमः ॐ ऐं ह्रीं श्रीं लोपामुद्रार्चितश्रीमच्चरणाय नमो नमः ॐ ऐं ह्रीं श्रीं सहस्ररतिसौन्दर्यशरीराय नमो नमः ॐ ऐं ह्रीं श्रीं भावनामात्रसन्तुष्टहृदयायै नमो नमः ॐ ऐं ह्रीं श्रीं सत्यसम्पूर्णविज्ञानसिद्धिदायै नमो नमः ह्रीं श्रीं श्रीलोचनकृतोल्लासफलदायै नमो नमः ॐ ऐं ह्रीं श्रीं श्रीसुधाब्धिमणिद्वीपमध्यगायै नमो नमः ॐ ऐं ह्रीं श्रीं दक्षाध्वरविनिर्भेदसाधनायै नमो नमः ॐ ऐं ह्रीं श्रीं श्रीनाथसोदरीभूतशोभिताय नमो नमः ॐ ऐं ह्रीं श्रीं चन्द्रशेखरभक्तार्तिभञ्जनाय नमो नमः ॐ ऐं ह्रीं श्रीं सर्वोपाधिविनिर्मुक्तचैतन्याय नमो नमः ॐ ऐं ह्रीं श्रीं नामपारायणाभीष्टफलदायै नमो नमः ॐ ऐं ह्रीं श्रीं सृष्टिस्थितितिरोधानसङ्कल्पायै नमो नमः ॐ ऐं ह्रीं श्रीं श्रीषोडशाक्षारिमन्त्रमध्यगायै नमो नमः ॐ ऐं ह्रीं श्रीं दिव्यमूर्त्यै नमो नमः ॐ ऐं ह्रीं श्रीं भक्तहंसपरिमुख्यवियोगायै नमो नमः ॐ ऐं ह्रीं श्रीं मातृमण्डलसंयुक्तललितायै नमो नमः ऐं ह्रीं श्रीं बण्डधैत्यमहासत्त्वनाशनाय नमो नमः ॐ ऐं ह्रीं श्रीं क्रूरभण्डशिरश्चेदनिपुणायै नमो नमः ॐ ऐं ह्रीं श्रीं धात्राच्युतसुराधीशसुकधायै नमो नमः ॐ ऐं ह्रीं श्रीं चण्डमुण्डनिशुम्भादिकण्डनाय नमो नमः ॐ ऐं ह्रीं श्रीं रक्ताक्षरक्तजिह्वादिशिक्षणायै नमो नमः ॐ ऐं ह्रीं श्रीं महिषासुरधोर्वीर्य निग्रहायै नमो नमः ह्रीं श्रीं अभ्रकेशमहोत्साहकारणाय नमो नमः ॐ ऐं ह्रीं श्रीं महेशयुक्तनटनतत्पराय नमो नमः ॐ ऐं ह्रीं श्रीं निजभर्तृमुखाम्भोजचिन्तनायै नमो नमः ह्रीं श्रीं वृषभध्वजविज्ञानभावनाय नमो नमः ॐ ऐं ह्रीं श्रीं जन्ममृत्युजरारोगभञ्जनायै नमो नमः ॐ ऐं ह्रीं श्रीं विधेयमुक्तिविज्ञानसिद्धिदायै नमो नमः ऐं ह्रीं श्रीं कामक्रोधादिषड्वर्गनाशनाय नमो नमः ॐ ऐं ह्रीं श्रीं राजराजार्चितपदसरोजायै नमो नमः ॐ ऐं ह्रीं श्रीं सर्ववेदान्तसंसिद्धस्तुतत्वाय नमो नमः ॐ ऐं ह्रीं श्रीं श्रीवीरभक्तविज्ञाननिधानाय नमो नमः ॐ ऐं ह्रीं श्रीं अशेषदुष्टतनुजसूदनाय नमो नमः ॐ ऐं ह्रीं श्रीं साक्षात् श्रीदक्षिणामूर्तिमनोज्ञायै नमो नमः ऐं ह्रीं श्रीं पूज्य महिमायै नमो नमः ॐ ऐं ह्रीं श्रीं दक्षप्रजापतिसुतवेषढ्यायै नमो नमः ॐ ऐं ह्रीं श्रीं सुमभाणेक्षुकोदण्डमण्डितायै नमो नमः ॐ ऐं ह्रीं श्रीं मङ्गलायै नमो नमः ॐ ऐं ह्रीं श्रीं शरीरायै नमो नमः ॐ ऐं ह्रीं श्रीं महादेवरौच्योत्सुक्यमहादेव्यै नमो नमः ఏతి శ్రీ లలితాష్టోత్తర శతనామావళి సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం శ్రీ మాతృ నమహాని కామెంట్ చేయండి